राम राम राम, स्वागतम्। गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। शारदा शारदाम्बोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत्। विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। असाध्य साधक स्वामिन् असाध्यं तव किं वद रामदूत दया सिन्धो मत्कार्यं साधय प्रभो। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। Ram Ram Ram. Swagatam for all of you for the 25th class of learning to chant Vishnu Sahasranama Stotram. My sincere salutations to all the elderly scholars, elderly people who are with us in this journey. And thank you for all of you, Dhanyavadaha, for joining today's class. In today's class, what we will do is we will chant the few dhyana shlokas as always, and then whatever the 91 shlokas that we have learnt in last few classes, we will chant it once again, and then learn from 91 to hopefully till 100, depending on the time. And then if the time permits, we will also do some practice. That's what is planned for today. Dhanyavadaha. With that, we will start. ॐ शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकतैर्मौक्तिकानां मालाक्लप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदाशङ्खपाणिर्मुकुन्दः। भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाशिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः। अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं। नमामि विष्णुं शिरसा चतुर्भुजम्। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतम्। चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। विश्वोऽष्टर्वषट्कारः भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावः भूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो हृषीकेशः पद्मनाभोऽमरः प्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः। अग्राह्यः शाश्वतः कृष्णः लोहिताक्षः प्रदर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणः ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भः माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः। वसुर्वसुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनिःश्रुतिश्रवाः अमृतः शाश्वतस्थाणुः वरारोहो महातपाः। सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंश्चतुर्भुजः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरोर्जितः अतीन्द्रः सङ्ग्रहः सर्गः धृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी वीरः माधवो वधुः अतीन्द्रियो महामायः महोत्साहो महाबलः। महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देश्यवपुः श्रीमानमेयात्मा महादृधृक्। महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः। मरीर्चिर्दमनोहंसः सुपूर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणशास्ता विश्रुतात्मा सुरारिः। गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः। अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तकोपह्निः अनिरोधरणीधरः। सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः। असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुतिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः। वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः। ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः। अमृतांशुद्भवो भानुः सुरेश्वरः औषधं जगतः सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः। युगादिकृद्युगावर्तः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित। इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः। स्कन्दस्कन्दधरो धुर्यः वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः। अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलशतावर्तः पद्मी पद्मनिभेक्षणः। पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिर्ऋद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यः लक्ष्मीवान् समितिञ्जयः। विक्षरो रोहितो मार्गः हेतुर्दामोदरः सहः महीधरो महाभागः वेगवानमिताशनः। उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः। व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः। रामो विरामो विरतः मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नः व्याप्तो वायुरधोक्षजः। ऋतुः सुदर्शनः कालः परमेष्ठि परिग्रहः उग्रः संवत्सरो दक्षः विश्रामो विश्वदक्षिणः। विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशः महाभोगो महाधनः। अनिर्विण्णस्थविष्ठो भूः धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः। यज्ञयुज्यो महेज्यश्च क्रतुसत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधः वीरबाहुर्विदारणः। स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। धर्मगुप्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः। गभस्तिनेमि सत्त्वस्थं सिंहो भूतमहेश्वरः। आदिदेवो महादेवः देवेशो देवभृद्गुरुः। Let me repeat the shloka. गभस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः। आदिदेवो महादेवः देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमपोऽमृतपः सोमः पुरुजित्पुरुसत्तमः। विनयो जय सत्यसन्धः दाशार्हः सात्वतां पतिः। जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः। अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः। अजो महार्हः स्वाभाव्यः जितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः। महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः। त्रिपदस्त्रिदशाध्यक्षः महाशृङ्गः कृतान्तकृत। महावराहो गोविन्दः सुषेणः कनकाङ्गदी। गुह्यो गभीरो गहनः गुप्तश्चक्रगदाधरः। वेधास्वाङ्गो जितः कृष्णः दृढसङ्कर्षणोच्युतः। वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः। भगवान् भगहानन्दी वनमाली हलायुधः। आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः। सुधन्वा खण्डपरशुः दारुणो द्रविणप्रदः। दिवस्पृक् सर्वदृग्व्यासः वाचस्पतिरयोनिजः। त्रिसामासामगः सामः निर्वाणं भेषजं भिषक्। संन्यासकृच्चमश्शान्तो निष्ठा शान्तिः परायणम्। शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः। श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः। श्रीरः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः। श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः। स्वक्षस्वङ्गशतानन्दः नन्दिर्ज्योतिर्गणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः। उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतस्थिरः। भूषयो भूषणो भूतिः विशोकः शोकनाशनः। अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः। कालनेमिनिहावीरः शौरिः शूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः। कामदेवः कामपालः कामी कान्तः कृतागमः। अनिर्देश्य वपुर्विष्णुः वीरोऽनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः। ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रतुर्महायज्वा महायज्ञो महाहविः। स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः। पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः। मनोजवस्तीर्थकरः वसुरेता वसुप्रदः। वसुप्रदो वासुदेवः वसुर्वसुमना हविः। सद्गतिः सद्गतिः सत्ता सद्भूतिः सत्परायणः। शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः। भूतावासो वासुदेवः सर्वासु निलयो नलः। दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः। विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः। एकोनैकस्तवः कः किं यत्पत्पदमनुत्तमं लोकबन्धुर्लोकनाथः माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गः वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यः घृताशीरचलश्चलः। अमानी मानदो मान्यः लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः। तेजो वृषोद्युतिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रः नैकशृङ्गो गदाग्रजः। चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात्। समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गः दुरावासो दुरारिः। शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दः रत्ननाभः सुलोचनः अर्को वाचसनः शृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तः महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरोऽश्वत्थः चाणूरान्ध्रनिषूदनः। सहस्रार्चित् सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यः भयकृद्भयनाशनः। अणुर्बृहत्कशस्थूलः गुणभिन्निर्गुणो महान् अधृतस्वधृतस्वास्यः प्राग्वंशो वंशवर्धनः। भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमः श्रवणः क्षामः सुपर्णो वायुवाहनः। धन्यवादः। So we have learnt till 91st shloka in the Vishnu Sahasranama Stotram. Just for some people who might have a doubt, why can't we tell only 10 shlokas and learn the new shlokas? Is why are we telling all the 91 shlokas? Is so that in next few classes, by the time we complete the Vishnu Sahasranama Stotram in the class, we should be able to chant flawlessly without any mistakes. So when these panelists are chanting, we will also chant along with them, so that if there are any doubts, if there are any corrections, you can make those corrections. And also we will be able to chant the Vishnu Sahasranama spontaneously. That's the reason we are taking time, even though it is taking little more time, we're taking this time to chant the entire syllabus that what we have learned in the Sahasranama Stotram. Thank you. Ishu. Dhanurdharo dhanurvedah. Dhanurdharo dhanurvedah. Dhanurdharo dhanurvedah. Dando damayita damaha. Dando damayita damaha. Dando damayita damaha. Aparajitah sarvasahah. Aparajitah sarvasahah. Aparajitah sarvasahah. Niyanta niyamo yamaha. Niyanta niyamo yamaha. Niyanta niyamo yamaha. Tamam. Letters to know in this notice in the shloka. Dhanurdharaha. Dha is Mahaprana. Again one more dha. Dhanurdharaha. There is Rakara also. Dhanurdharaha. Then Dhanurvedaha, again one more Mahaprana. There, so three Mahapranas in the first line. In the second line, Aparajitaha Sarvasahaha, Aparajita Sarvasahaha. That's how it is pronounced. Notice while chanting this shloka. Dhanurdharo Dhanurvedaha, दण्डो दमयिता दमः अपराजितः सर्वसहः नियन्ता नियमो यमः। धनुर्धरो धनुर्वेदः दण्डो दमयिता दमः अपराजितः सर्वसहः नियन्ता नियमो यमः। धनुर्धरो धनुर्वेदः दण्डो दमयिता दमः अपराजितः सर्वसहः नियन्ता नियमो यमः। धनुर्धरो धनुर्वेदः दण्डो दमयिता दमः अपराजितः सर्वसहः नियन्ता नियमो यमः। धनुर्धरो धनुर्वेदः दण्डो दमयिता दमः अपराजितः सर्वसहः नियन्ता नियमो यमः। धनुर्धरो धनुर्वेदः दण्डो दमयिता दमः अपराजितः सर्वसहः नियन्ता नियमो यमः। उर्मि। सत्त्ववान् सात्विकः सत्यः। सत्त्ववान् सात्विकः सत्यः। सत्त्ववान् सात्विकः सत्यः। सत्यधर्मपरायणः। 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 अभिप्रायः प्रियार्होर्हः। अभिप्रायः प्रियार्होर्हः। अभिप्रायः प्रियाहोर्हः। प्रियार्होर्हः। अभिप्रायः प्रियार्होर्हः। अभिप्रायः प्रियार्होर्हः। प्रियकृत् प्रीतिवर्धनः। प्रियकृत् प्रीतिवर्धनः। प्रियकृत् प्रीतिवर्धनः। Let us to know in this shloka, Sattvavan Satvikah Satyah Satvikah Satyah. The visarga followed by sakara. Then Satya Dharma Parayanaha. Dha is Mahaprana. Note that. In the second line, Abhiprayah. Bha is Mahaprana. Abhiprayah. Then visarga Abhiprayah. Visarga is followed by pakara. Abhiprayah. Abhiprayah Priyarhorhah. Here what you need to know is there is one rakara here and there is another rakara here. So you need to know, you need to pronounce both. Priyarhorhah, Priyarhah, Arhah, Priyarhorhah. So two rakaras should come there. Then Priyakrit Preeti Vardhanah. Dha is Mahaprana again. Note all these while chanting this shloka. Sattvavan Satvikah Satyah Satyadharma Parayanah. Sattvavan Satvikah Satyah Satyadharma Parayanah. Sattvavan Satvikah Satyah Satyadharma Parayanah. Abhiprayah Priyarhorhah Priyakrit Preetivardhanah. Abhiprayah Priyarhorhah Priyakrit Preetivardhanah. Abhiprayah Priyarhorhah Priyakrit Preetivardhanah. Sattvavan Satvikah Satyah Satyadharma Parayanah. Abhiprayah Priyarhorhah Priyakrit Preetivardhanah. Sattvavan Satvikah Satyah Satyadharma Parayanah. Abhiprayah Priyarhorhah Priyakrit Preetivardhanah. Sattvavan Satvikah Satyah सत्यधर्मपरायणः। अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः। रश्मि। विहाय सगतिर्ज्योतिः। विहाय सगतिर्ज्योतिः। विहाय सगतिर्ज्योतिः। सुरुचिर्हुत भुग्विभुः। सुरुचिर्हुत भुग्विभुः। सुरुचिर्हुत भुग्विभुः। रविर्विरोचनः सूर्यः। रविर्विरोचनः सूर्यः। रविर्विरोचनः सूर्यः। सविता रविलोचनः। सविता रविलोचनः। सविता रविलोचनः। Let us to know in this note in this shloka, Vihaya Sagatir Jyotihi, again one rakara is there. Sagatihi Jyotihi, Sagatir Jyotihi. So rakara needs to be pronounced there. In the second half, Surachir Huta Bhug Vibhuhu, Bha is Mahaprana, Bhug Vibhuhu, again Bha is Mahaprana. Suruchihi, Suruchir Huta, again rakara is there. Suruchir Huta Bhug Vibhuhu, that's how we will pronounce. In the second line, Ravir Virochanaha, again one rakara there. Ravir Virochanaha Suryaha, Visarga followed by Sakara, Ravir Virochana Suryaha. So note all this while chanting this shloka. Vihaya sagatir jyotihi suruchirhuta bhugvibhuhu. Vihaya sagatir jyotihi suruchirhuta bhugvibhuhu. Vihaya sagatir jyotihi suruchirhuta bhugvibhuhu. Ravir virochana suryah savita ravilocanah. Ravir virochana suryah savita ravilocanah. Ravir virochana suryah savita ravilocanah. Vihaya sagatir jyotihi suruchirhuta bhugvibhuhu. Ravir virochana suryah savita ravilocanah. Vihaya sagatir jyotihi suruchirhuta bhugvibhuhu. Ravir virochana suryah savita ravilocanah. Vihaya sagatir jyotihi suruchirhuta bhugvibhuhu. Ravir virochana suryah savita ravilocanah. Ishu. Ananto huta bhugbhokta. Ananto huta bhugbhokta. Ananto huta bhugbhokta. Sukhado naikajograjah. Sukhado naikajograjah. Sukhado naikajograjah. Anirvinnah sadamarshi. Anirvinnah sadamarshi. Anirvinnah sadamarshi. Lokadhishthanamad-bhutah. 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 Tamam. The letters to know in this note in this shloka. Ananto huta bhug, bha is Mahaprana. Bhokta, I have not highlighted, I will correct it later. Huta bhug bhokta, bha is again Mahaprana. Huta bhug bhokta. Sukhadah, sukhado, gha is again Mahaprana. Naikajograjaha in the second line. Anirvinnaha sadamarshi, anirvinna sadamarshi, since Visarga is followed by Sakara. And in the last pada, Lokadhisthana madbhutah. There are three Mahapranas. Dha, Lokadhisthana, tha is Mahaprana. Lokadhisthana adbhutah, bha is again Mahaprana. You have to pronounce all the three Mahapranas. Please note all this while chanting this shloka. अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः। अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः। अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः। अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः। अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः। अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः। अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः। उर्मि। सनात् सनातनतमः। सनात् सनातमतमः। No, it's wrong. Sanat sanat sanan. Can you say it again? I'm sorry. Sanat sanat sanatanatamaha. Sanat sanatanatamaha. Sanat sanatanatamaha. Kapilah kapiravyayah. Kapilah kapiravyayah. Kapilah kapiravyayah. स्वस्ति स्वस्ति कृत स्वस्ति। स्वस्ति स्वस्ति कृत स्वस्ति स्वस्ति कृत स्वस्ति। स्वस्ति स्वस्ति कृत स्वस्ति। स्वस्ति भुक् स्वस्ति दक्षिणः। स्वस्ति भुक् स्वस्ति दक्षिणः। Swasti bhuk swasti dakshinaha. I will teach once again. Please repeat. Sanat sanatanatamaha. Sanat sanatanatamaha. Sanat sanatanatamaha. Kapilah kapiravyayah. Kapilah kapiravyayah. Kapilah kapiravyayah. Swasti daswasti krit swasti. Swasti daswasti krit swasti. Swasti daswasti krit swasti. Swasti bhuk swasti dakshinah. Swasti bhuk swasti dakshinah. Swasti bhuk swasti dakshinah. Good. So let us to note in this shloka sanat sanatanatamaha kapilah kapiravyayah kapilah kapiravyayah, since visarga is followed by kakara. In the second line swastidah swastikrit swasti, the visarga is followed by sa again, swastida swastikrit. Then in the last pada swasti bhuk, bha is mahaprana, swasti bhuk swasti dakshinah. Note these while chanting this shloka. Sanat sanatanatamaha kapilah kapiravyayah. Sanat sanatanatamaha kapilah kapiravyayah. Sanat sanatanatamaha kapilah kapiravyayah. Swasti daswasti krit swasti. स्वस्ति भुक् स्वस्ति दक्षिणः। स्वस्ति दस्वस्ति कृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। स्वस्ति दस्वस्ति कृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। सनात् सनातनतमः कपिलः कपिरव्ययः। स्वस्ति दस्वस्ति कृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। सनात् सनातनतमः कपिलः कपिरव्ययः। स्वस्ति दस्वस्ति कृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। सनात् सनातनतमः कपिलः कपिरव्ययः। स्वस्ति दस्वस्ति कृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। रश्मि। अरौद्रः कुण्डली चक्री। अरौद्रः कुण्डली चक्री। अरौद्रः कुण्डली चक्री। विक्रम्यूर्जितशासनः। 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 शब्दातिगः शब्दसहः। शब्दातिगः शब्दसहः। शब्दातिगः शब्दसहः। शिशिरः शर्वरीकरः। शिशिरः शर्वरीकरः। शिशिरः शर्वरीकरः। In this shloka, things that you need to know, note is Araudraha Kundali, Araudrah Kundali, Visarga followed by Kakara. Then in the first line, Vikram Yurjita Shasanaha, there is Ma, Ya, Ja and Rakara. So you have to pronounce all the four letters. Vikram Yurjita Shasanaha, that's how it is pronounced. In the second line, Shabdatigah Shabdasaha, Visarga followed by Shakara, Shabdatigah Shabdasaha. Shishiraha Sharvarikaraha, again Visarga followed by Shakara, Shishira Sharvarikaraha. Note all this while chanting this shloka. Araudrah Kundali Chakri Vikram Yurjita Shasanaha. Araudrah Kundali Chakri Vikram Yurjita Shasanaha. Araudrah Kundali Chakri Vikram Yurjita Shasanaha. Shabdatigah Shabdasaha Shishirah Sharvarikaraha. Shabdatigah Shabdasaha Shishirah Sharvarikaraha. Shabdatigah Shabdasaha Shishirah Sharvarikaraha. Araudrah Kundali Chakri Vikram Yurjita Shasanaha. Shabdatigah Shabdasaha Shishirah Sharvarikaraha. Araudrah Kundali Chakri Vikram Yurjita Shasanaha. Shabdatigah Shabdasaha Shishirah Sharvarikaraha. Araudrah Kundali Chakri Vikram Yurjita Shasanaha. Shabdatigah Shabdasaha Shishirah Sharvarikaraha. Issue. Akrurah Peshalo Dakshah. Akrurah Peshalo Dakshah. Akrurah Peshalo Dakshah. Dakshinah Kshaminam Varah. Dakshinah Kshaminam Varah. Dakshinah Kshaminam Varah. Vidvattamo Vitabhayah. Vidvattamo Vitabhayah. Vidvattamo Vitabhayah. Punya पुण्यश्रवणकीर्तनः। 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 Let us to note in this shloka, akruraha peshalah peshalo, akrurah peshalo, visarga followed by pakara. Dakshah, dakshinah, dakshinah kshaminam. Since visarga is followed by ksha, there we split. Dakshinah kshaminam, kshaminam varaha, anuswara follow. This is anuswara. If it is coming after many classes or many shlokas. Anuswara followed by va, kshaminam varaha. That's how we pronounce it. Then in the second line, vidvattamo vita bhayah, bha is mahaprana, punya shravana kirtanaha. Note these letters while chanting this shloka. Akrurah peshalo dakshah dakshinah kshaminam varah. Akrurah peshalo dakshah dakshinah kshaminam varah. Akrurah peshalo dakshah dakshinah kshaminam varah. Issue there, the kshaminam varah, there is no extra required there. Kshaminam varah. Akrurah peshalo dakshah dakshinah kshaminam varah. Akrurah peshalo dakshah dakshinah kshaminam varah. Vidvattamo vitabhayah punyashravana kirtanah. Vidvattamo vitabhayah punyashravana kirtanah. Vidvattamo vitabhayah punyashravana kirtanah. Akrurah peshalo dakshah dakshinah kshaminam varah. Vidvattamo vitabhayah punyashravana kirtanah. Akrurah peshalo dakshah dakshinah kshaminam varah. Vidvattamo vitabhayah punyashravana kirtanah. Akrurah peshalo dakshah dakshinah kshaminam varah. Vidvattamo vitabhayah punyashravana kirtanah. Urmi. Uttarano dushkritiha. Uttarano dushkritiha. Uttarano dushkritiha. Punyo duswapnanashanah. Punyo duswapnanashanah. Punyo duswapnanashanah. Punyo duhswapnanashanah. Punyo duhswapnanashanah. Punyo duhswapnanashanah. Veerah rakshanah santah. Veerah rakshanah santah. Veerah rakshanah santah. Jeevanah paryavasthitah. Jeevanah paryavasthitah. Jeevanah paryavasthitah. Let us note in this shloka, punyo duhswapna nashanah, duhswapna nashanah. That's how it is pronounced. In the second line, veeraha rakshanah santah rakshanah santah jeevanah paryavasthitah. Visarga followed by pakara. Jeevanah paryavasthitah. Tha is mahaprana there. Please note this while chanting the shloka. Uttarano dushkritiha punyo duhswapna nashanah. Uttarano dushkritiha punyo duhswapnanashanah. Uttarano dushkritiha punyo duhswapnanashanah. Urmi, slight modification is required here. I slightly hear it as dushkritiha. It is kri, not kri. Dushkritiha uttarano dushkritiha kri, not. I can slightly hear a ikara there. Ikara is not there. Dushkritiha punyo duswapna nashanaha. Uttarano dushkritiha punyo duswapna nashanaha. Uttarano dushkritiha punyo duswapna nashanaha. Veeraha rakshanah santah जीवनः पर्यवस्थितः। वीरः रक्षणः सन्तः जीवनः पर्यवस्थितः। वीरः रक्षणः सन्तः जीवनः पर्यवस्थितः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणः सन्तः जीवनः पर्यवस्थितः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणः सन्तः जीवनः पर्यवस्थितः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणः सन्तः जीवनः पर्यवस्थितः। रश्मि, अनन्तरूपोऽनन्तश्रीः। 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 जितमन्युर्भयापहः। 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 चतुरर्षो गभीरात्मा। चतुरश्रो गभीरात्मा। चतुरश्रो गभीरात्मा। विदिशो व्यादिशो दिशः। विदिशो व्यादिशो दिशः। विदिशो व्यादिशो दिशः। In this shloka, things to note. Jita manyur bhayapaha, bha is Mahaprana. Then in the second line, Gabhiratma, bha is again Mahaprana. Anantarupo nantashrihi jita manyur bhayapaha. Anantarupo nantashrihi jita manyur bhayapaha. Anantarupo nantashrihi जितमन्युर्भयापहः। चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः। चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः। चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनन्तरूपोऽनन्तश्रीः जितामन्युर्भयापहः। चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनन्तरूपोऽनन्तश्रीः जितमन्युर्भयापहः। चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनन्तरूपोऽनन्तश्रीः जितमन्युर्भयापहः। चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः। Uttamam. Now we will learn all the shlokas that we learnt. We'll chant all the shlokas that we learnt newly today. Rashmi, please do the anucharanam. धनुर्धरो धनुर्वेदः दण्डो दमयिता दमः अपराजितः सर्वसहः नियन्ता नियमो यमः। धनुर्धरो धनुर्वेदः दण्डो दमयिता दमः अपराजितः सर्वसहः नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः। सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः। विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः। विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः। सनात् सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। सनात् सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। अरौद्रः कुण्डली चक्री विक्रम्योर्जितशासनः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः। अरौद्रः कुण्डली चक्री विक्रम्योर्जितशासनः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः। अक्रूरः पेशलो दक्षः दक्षिणः क्षमिणां वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः। अक्रूरः पेशलो दक्षः दक्षिणः क्षमिणां वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तः जीवनः पर्यवस्थितः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तः जीवनः पर्यवस्थितः। अनन्तरूपोऽनन्तश्रीः जितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनन्तरूपोऽनन्तश्रीः जितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः। उत्तमं, धन्यवादः। Today it's just we finished at 8:30. Maybe we might not have time for practice. One small announcement or request is, as we are approaching the last shloka of the Vishnu Sahasranama, if there is anything that we can do for you to help to learn chanting or learn memorizing, please give us your feedback. If we can do something more, much more better. Please give us some feedback in the next coming classes, if at all, if it is applicable or if it is practical, if we can make those adjustments, we'll try to incorporate those changes in the classes. So please, either you can write the comments here, or you can write directly to yathirajan.vyoma@gmail. Please give me your feedback if there's anything that you think we can do to help you to chant better or to memorize better, that we will try to incorporate many of those. Since we are already at 8:31 India time, we will not do the practice today. We'll try to do that in the next week. I'm sorry for the people who have already raised your hand. I see that there are many people who have raised your hand. I'm sorry that we'll not be able to do the practice today. We'll try to do it in the next class. As always, the request is please continue your chanting Vishnu Sahasranama every day. That itself will remove the Kantaka that has come to the world today. Please continue your prayers, continue chanting the Vishnu Sahasranama every day. Dhanyavadaha. Ram Ram Ram.